నారాయణీయం దశకం 17 उत्तानपादनपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्यासु नीतिरिति भर्तुरनादृतासा त्वामेव नित्यमगतिः शरणं गताभूत् अङ्के पितुः सुरुचिपुत्रकमुत्तमं तं दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुःसन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवस्ये दूरं दुरिक्तिनिहतः सगतो निजाम्भां सापि स्वकर्मगतिसन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शंसा आकन्यसोऽपि भवदर्चननिश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारदनिवेदितमन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषण्णहृदये नगरीं गतेन श्रीनारदेन परिसान्त्वितचित्तमुवृत्तौ बालस्त्वदर्पितमनः क्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान् तावत् तपोबलनिरुच्यो वसिते दिगन्ते देवादितस्त्वमुदयत्करुणार्थचेताः त्वद्रूपचिद्रसलिनीलमतेः पुरस्तात् आविर्बभूविद विभो गरुडाधिरूढः त्वद्दर्शनप्रमदभारततरङ्गितं तं दृग्भ्यां निमग्नमिव रूपरसायने ते तुष्टोषमाणमवगम्य कपोलदेशे संसृष्टवानसि धरेण तथा धरेण तावद्विबोधविमलं प्रणुवन्तमेनम् आभाषदास्त्वमवगम्य तदीयभावं राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम् इत्योषिषि त्वयि गतेनुपनन्दनोऽसौ आनन्दिता किल जनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमातृतराज्यभारः यक्षेण देवनिहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मुनुक्त्या शान्त्या प्रसन्नहृदयाद्दनदादुपेतात् त्वद्भक्तिमेव सुदृढा मौरुणोन्महात्मा अन्ते भवत्पुरुषनीतविमानयातो मात्रा समं ध्रुवपदे मुदितो यमास्ते एवं स्वभृत्य जनपालनलोलधिस्त्वं वातालयाधिपनिरुन्धि मम मयोघान् ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय नारायण अखिल गुरो भगवन्नमस्ते श्रीहरये नमः।